Yes, Prabhu. Hare Krishna, everyone. We are learning Srimad Bhagavatam, important verses. We are in the 10th canto. Today we will record 10.33.29 onwards. Listen attentively to the shlokas. Om Namo Bhagavate Vasudevaya Shri Shuka Uvacha Dharma Vyatikramo Drishta ईश्वराणां च साहसं तेजीयशां न दोषाय वर्णे सर्वभुजो यथा 10.33.39 विक्रीडितं व्रजवधूभिरिदं च विष्णोः श्रद्धान्वितोऽनुशृणुयात् अथ वर्णयेद्यः भक्तिं परां भगवति प्रतिलभ्य कामम् हृद्रोगम् आश्वपहिनोत् यचिरेण धीरः 10.52.43 यस्याङ्घ्रिपङ्कजरज स्नपनं महान्तः वाञ्छन्त्युमापतिरिवात्मतमोपहत्यै यर्ह्यम्बुजाक्ष न लभेय भवत्प्रसादम् जह्याम् आसून् व्रत कृशान् शत जन्मभिः स्यात् 10.81.16 वाहं दरिद्रपापीयान् क्व कृष्ण श्रीनिकेतनः ब्रह्मबन्धुरिति स्माहं बाहुभ्यां परिरम्भितः 10.82.44 मयि भक्तिर्हि भूतानाम् अमृतत्वाय कल्पते दिष्ट्या यद् आसीन्मत्स्नेहः भवतीनां मत् आपनः 10.82.48 आहुश्च ते नलिननाभपदारविन्दम् योगैश्वरे हृदि विचिन्तयम् अगाधबोधैः संसारकूपपतितोत्तरणावलम्बम् गेहं जुषामपि मनस्युदीयात् सदा नः 10.84.13 यस्यात्मबुद्धिकुणपेत्रिधातुके स्वधीकलत्रादिषु भौम इज्यधीः यत्तीर्थबुद्धिसलिलेन कर्हि चेत् जनेष्वविज्ञेषु स एव गोकरः 10.88.8 श्रीभगवानुवाच यस्याहम् अनुगृह्णामि हरिष्ये तद्धनं शनैः ततो धनं त्यजन्त्यस्य स्वजना दुःखदुःखितम् 10.90.48 जयति जननिवासो देवकी जन्मवादो यदुवरपरिषत् स्वैर्दोर्भिरस्यन्न धर्मम् स्थिरचरवृजिनग्न सुस्मितश्रीमुखेन व्रजपुरवनितानां वर्धयन् कामदेवम्
Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare